श्रीधनदा उवाच देवी देवमुपागम्य नीलकंठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं श्रीदेव्यो उवाच ताकट्टुलो उन्न बंगाराणि विडिपिंचि आ रोजु आन्लैन् रेटिके मेमु कोंटां शर्मा गोल्ड् कंपनी ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुंबिनां दरिद्रदलनोपायमञ्जिसैव धनप्रदम् श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगम् प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्मिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता भूभवांशभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणी धर्मदे धनदे देवि दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम् धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं यजनाय सुसत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि शशिप्रभमनोमूर्ते आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके सिद्धः सर्वाङ्गभूषिते दिव्याम्बरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवति मातः कलकण्ठरवामृते मुखामृते हासावलोकनैर्दिव्यर्भक्तिचित्तापहारिके रूपलावण्यतारुण्यकारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धलालये प्रयच्छ यजमानाय धनं धर्मैकसाधनम् मातस्त्वं मे विलम्बेन दिशश्व जगदम्बिके मातर्मे मावि कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासव वन्दिते धनदे यजमानाय वरदे वरदा भव यजनायैव ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशंकरे ब्रह्मण्ये ब्राह्मणे स्तोत्रं दरिद्रता व्याधिशमनं सुधनप्रदं श्रीकरे शंकरे श्रीदे प्रसीदमयिकिंकरे पार्वतीश प्रसादेन सुरेश किंकरेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः
सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवम् धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादाम्ने धनधान्यादि संपदः। श्रीधनदा उवाच देवी देवमुपागम्य नीलकंठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं। श्रीदेव्यो उवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुंबिनां दरिद्रदलनोपाय मञ्जिसैव धनप्रदम्। श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं सांजनेयं सहानुगम् प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्मिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता भूभवांशभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणी धर्मदे धनदे देवि दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरम् यजनाय सुसत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि शशिप्रभमनोमूर्ते आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके सिद्धः सर्वांगभूषिते दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चंद्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवति मातः कलकंठरवामृते मुखामृते हासावलोकनैर्दिव्यर्भक्तिचित्तापहारिके रूपलावण्यतारुण्यकारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धलालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशश्व जगदम्बिके मातर्मे मावि कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव यजनायैव ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशंकरे ब्रह्मण्ये ब्राह्मणे स्तोत्रं दरिद्रता व्याधिशमनं सुधनप्रदम्। श्रीकरे शंकरे श्रीदे प्रसीदमयि किंकरे पार्वतीश प्रसादेन सुरेश किंकरेरितम्।
श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेद्ध्रुवम् धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादाम्ने धनधान्यादिसंपदः। धनदा उवाच देवी देवमुपागम्य नीलकंठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं। श्रीदेव्यो उवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुंबिनां दरिद्रदलनोपाय मञ्जिसैव धनप्रदम्। श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगम् प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम् धनदं श्रद्धधानानां सद्यः सुलभकारकम् योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्मिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता भूभवांश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणी धर्मदे धनदे देवि दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं यजनाय सुसत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि शशिप्रभमनोमूर्ते आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके सिद्धः सर्वाङ्गभूषिते दिव्याम्बरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवति मातः कलकण्ठरवामृते मुखामृते हासावलोकनैर्दिव्यर्भक्तिचित्तापहारिके रूपलावण्यतारुण्यकारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धलालये प्रयच्छ यजमानाय धनं धर्मैकसाधनम् मातस्त्वं मे विलम्बेन दिशश्व जगदम्बिके मातर्मे मावि कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव यजनायैव ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशङ्करे ब्रह्मण्ये ब्राह्मणे स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदम्। श्रीकरे शङ्करे श्रीदे प्रसीदमयि किङ्करे
पार्वतीश प्रसादेन सुरेश किंकरेरितम् श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेद्ध्रुवम् धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादाम्ने धनधान्यादि संपदः। श्रीधनदा उवाच देवी देवमुपागम्य नीलकंठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं। श्रीदेव्यो उवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुंबिनां दरिद्रदलनोपाय मञ्जिसैव धनप्रदम्। श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं सांजनेयं सहानुगम् प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धधानानां सद्यः सुलभकारकम् योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्मिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता भूभवांश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणी धर्मदे धनदे देवि दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं यजनाय सुसत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि शशिप्रभमनोमूर्ते आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके सिद्ध सर्वांगभूषिते दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्त गुण संपन्ने सर्वलक्षणलक्षिते शरच्चंद्रमुखे नीले नीलनीरजलोचने चंचरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकंठरवामृते मुखामृते हासावलोकनैर्दिव्यर्भक्तिचित्तापहारिके रूपलावण्यतारुण्यकारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशश्व जगदम्बिके मातर्मे मावि कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव यजनायैव ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशंकरे ब्रह्मण्ये ब्राह्मणे स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदम्।
శ్రీకరే శంకరే శ్రీదే ప్రసీదమైకింకరే పార్వతీశ ప్రసాదేన సురేశ కింకరేరితం శ్రద్ధయా యే పఠిష్యంతి పాఠయిష్యంతి భక్తితః సహస్రమయుతం లక్షం ధనలాభో భవేద్ధ్రువం ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాంనే ధనధాన్యాది సంపదః ధనదా ఉవాచ దేవీ దేవముపాగమ్య నీలకంఠం మమ ప్రియం కృపయా పార్వతీ ప్రాహ శంకరం కరుణాకరం శ్రీదేవ్య ఉవాచ బ్రూహి వల్లభ సాధూనాం దరిద్రాణాం కుటుంబినాం దరిద్రదలనోపాయ మంజిసైవ ధనప్రదం శ్రీశివ ఉవాచ పూజయన్ పార్వతీ వాక్యమిదమాహ మహేశ్వరః ఉచితం జగదంబాసి తవ భూతానుకంపయా ససీతం సానుజం రామం సాంజనేయం సహానుగం ప్రణమ్య పరమానందం వక్ష్యేహం స్తోత్రముత్తమం ధనదం శ్రద్ధధానానాం సద్యః సులభకారకం యోగక్షేమకరం సత్యం సత్యమేవ వచో మమ పఠంతః పాఠయంతోపి బ్రాహ్మణైరాస్మికోత్తమైః ధనలాభో భవేదాశు నాశమేతి దరిద్రతా భూభవాంశ భవాం భూత్యై భక్తికల్పలతాం శుభాం ప్రార్థయేత్తాం యథా కామం కామధేనుస్వరూపిణీ ధర్మదే ధనదే దేవి దానశీలే దయాకరే త్వం ప్రసీద మహేశాని యదర్థం ప్రార్థయామ్యహం ధరామరప్రియే పుణ్యే ధన్యే ధనద పూజితే సుధనం ధార్మికం దేహి యజమానాయ సత్వరం యజనాయ సుసత్వరం రమ్యే రుద్రప్రియే రూపే రామరూపే రతిప్రియే శిఖీ సఖ మనోమూర్తే ప్రసీద ప్రణతే మయి శశిప్రభ మనోమూర్తే ఆరక్త చరణాం భోజే సిద్ధి సర్వార్థదాయికే సిద్ధసర్వాంగభూషితే దివ్యాంబరధరే దివ్యే దివ్యమాల్యోపశోభితే సమస్తగుణసంపన్నే సర్వలక్షణలక్షితే శరచంద్రముఖే నీలే నీలనీరజలోచనే చంచరీకచమూచారు శ్రీహారకుటిలాలకే మత్తే భగవతి మాతః కలకంఠరవామృతే ముఖామృతే హాసావలోకనైర్దివ్యర్భక్తిచిత్తాపహారికే రూపలావణ్యతారుణ్యకారుణ్యగుణభాజనే క్వణత్కంకణమంజీరే లసల్లీలాకరాంబుజే రుద్రప్రకాశితే తత్వే ధర్మాధారే ధరాలయే ప్రయచ్ఛ యజమానాయ ధనం ధర్మైక సాధనం మాతస్త్వం మే విలంబేన దిశశ్వ జగదంబికే మాతర్మే మావి కృపయా కరుణాగారే ప్రార్థితం కురు మే శుభే వసుధే వసుధారూపే వసువాసవ వందితే ధనదే యజమానాయ వరదే వరదా భవ యజనాయైవ బ్రహ్మణ్యైర్బ్రాహ్మణైః పూజ్యే పార్వతీ శివ శంకరే
ब्रह्मण्ये ब्राह्मणे स्तोत्रं दरिद्रता व्याधिशमनं सुधनप्रदम् श्रीकरे शंकरे श्रीदे प्रसीदमयिकिंकरे पार्वतीश प्रसादेन सुरेश किंकरेरितम् श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादाम्ने धनधान्यादि संपदः। धनदा उवाच देवी देवमुपागम्य नीलकंठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं श्रीदेव्यो उवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुंबिनां दरिद्रदलनोपाय मञ्जिसैव धनप्रदम् श्री शिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकंपया ससीतं सानुजं रामं सांजनेयं सहानुगं प्रणम्य परमानंदं वक्ष्येहं स्तोत्रमुत्तमं धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्मिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता भूभवांशभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणी धर्मदे धनदे देवि दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं यजनाय सुसत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि शशिप्रभमनोमूर्ते आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके सिद्धः सर्वांगभूषिते दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चंद्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवति मातः कलकंठरवामृते मुखामृते हासावलोकनैर्दिव्यर्भक्तिचित्तापहारिके रूपलावण्यतारुण्यकारुण्यगुणभाजने क्वणत्कंकणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्वे धर्माधारे धलालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशश्व जगदम्बिके मातर्मे मावि कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासव वन्दिते धनदे यजमानाय वरदे वरदा भव
यजनायैव ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशंकरे। ब्रह्मण्ये ब्राह्मणे स्तोत्रं दरिद्रता व्याधिशमनं सुधनप्रदम्। श्रीकरे शंकरे श्रीदे प्रसीदमैकिंकरे। पार्वतीश प्रसादेन सुरेश किंकरेरितम्। श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवम्। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादाम्ने धनधान्यादि सम्पदः।